ప్రజాపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆలశృణ్వన్నోతిభిః సీదసాదనం శ్రీమహాగణాధిపతయే నమః అస్య శ్రీరుద్రస్య ప్రశ్నస్య అఘోర ఋషిః అనుష్టుప్ ఛందః సంకర్షణమూర్తిస్వరూపో యోసావాదిత్యః పరమపురుషస్వయేష రుద్రో దేవత అగ్నిక్రతుజరమాయామిష్టకాయాగుంసతరుద్రీయే జపాభిషేకే వినియోగః నమః శంభవే చ అగ్నిహోత్రాత్మనే అంగుష్ఠాభ్యాం నమః మయో భవే చ దర్శపూర్ణమాసాత్మనే తర్జనేభ్యాం నమః నమః శంకరాయ చ చాతుర్మాస్యాత్మనే మధ్యమాభ్యాం నమః మయస్కరాయ చ నిరూఢపశుబంధాత్మనే అనామికాభ్యాం నమః నమః శివాయ చ జ్యోతిష్టోమాత్మనే కనిష్ఠికాభ్యాం నమః శివతరాయ చ సర్వకృత్వాత్మనే కరతలకరపృష్ఠాభ్యాం నమః నమః శంభవే చ అగ్నిహోత్రాత్మనే హృదయాయ నమః మయో భవే చ దర్శపూర్ణమాసాత్మనే శిరసే స్వాహా నమః శంకరాయ చ చాతుర్మాస్యాత్మనే శిఖాయై వషట్ మయస్కరాయ చ నిరూఢపశుబంధాత్మనే కవచాయహం నమః శివాయ చ జ్యోతిష్టోమాత్మనే నేత్రత్రయాయ వౌషట్ శివతరాయ చ సర్వకృత్వాత్మనే హస్త్రాయ ఫట్ భూర్భువస్వరోమితి దిగ్బంధః ధ్యానం ఆపాతాళనభస్తలాంతభువన బ్రహ్మాండమాభిస్ఫురత్ జ్యోతిష్పాటికలింగమౌళిమిలసత్పూర్ణేందువాంతామృతైః అస్తోకాప్లుతమేకమీశమనిశం రుద్రానువాకాం జపన్ ధ్యాయే దీక్షితసిద్ధయే ధ్రువపదం విప్రోభిషించేత్ శివం బ్రహ్మాండం వ్యాప్తదేహాభసితహిమరుచాభాసమానా భుజంగైః కంఠే కాలాః కపర్దాః కలితశశికలాశ్చండకోదండహస్తాః త్రియక్షారుద్రాక్షమాలా సులలితమపుషశాంభవామూర్తిభేదాః రుద్రాశ్రీరుద్రసూక్తప్రకటితవిభవానః ప్రయచ్ఛంతు సౌఖ్యం ఓం నమో భగవతే రుద్రాయ ఓం నం నమస్తే రుద్రమన్యవ ఉతో దైషవే నమః నమస్తే అస్తు ధన్వనే బాహుభ్యాముతదే నమః యా దైష శివతమా శివం బభూవతే ధనుః శివాశరవ్యా యాతవతయా నా రుద్రమృడయా యా తే రుద్ర శివా ధనోరఘోరా పాపకాశినీ తయా నస్తనువాశంతమయా గిరిశంతాభిజాగసీః యామిషం గిరిశంతహస్తే బిభర్షస్తవే శివాంగిరిత్రదాంగురుమాహికుంసే పురుషం జగత్ శివే నవచసా త్వా గిరిశాచ్ఛావదామసి యథా నః సర్వమిజ్జగత యక్ష్మకుం సుమనా అసత్ అధ్యవోచదధి భక్తా ప్రథమో దైవ్యాభిషక్ అహీగుశ్చ సర్వాంజంభయం సర్వాశ్చ యాతు ధాన్యః అసంయస్తామ్రో అరుణ ఉత బభ్రుస్సు మంగళః యే చేమాగుం రుద్రా అభితో దిక్షుశ్రితాః సహస్రశో వైశాగుం హేన ఈమహే అసంయోభసర్పతి నీలగ్రీభో విలోహితః ఉదైనం గోపా అదృశన్ అదృశన్నుదహార్యః ఉదైనం విశ్వాభూతాని సదృష్టో మృడయాదినః నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీఢుషే అధోయే అస్య సత్వానోహంతేభ్యోకరం నమః ప్రమంచధన్వనస్త్వమభయోరాత్మయోర్జాం యా
ಸ್ವಶ್ಚ ದೇಹಸ್ಥ ಇಹ ಬಹ್ಪರಾತ ಭಗವೋ ಭವ ಅವದತ್ಯಧನುಸ್ವಗಂ ಸಹಸ್ರಾಕ್ಷಸಿತೇಷುಧೇ ನಿಶೀಲ್ಯ ಶೈಲ್ಯಾನಾಂ ಮುಖ ಶಿವೋ ನಃ ಸುಮನಾ ಭವ ವಿಜ್ಯಂಧನಃ ಕಪದ್ದಿನೋ ವಿಶಲ್ಯೋ ಬಾಣವಾಗುಂ ಹುತ ಅನೇಷನ್ಹಸ್ಯೇಷವ ಆಭುರಸ್ಯ ನಿಷಂಗಧಿಃ ಯಾತೆ ಹೇ ದರ್ಮೇಢುಷ್ಟಮಹಸ್ತೆ ಬಭೂವ ತೇ ಧನುಃ ತಯಾಸ್ಮಾನುಷ್ಟತಸ್ತ್ವಮಯಕ್ಷ್ಮಯಾ ಪರಿಭುಜ ನಮಸ್ತೆ ಅಸ್ತ್ವಾಯುಧಾಯಾನಾತತಾಯ ಧೃಷ್ಣವೇ ಉಭಾಭ್ಯಾಮುದತೇ ನಮೋ ಬಾಹುಭ್ಯಾಂ ದವಧನ್ವನೇ ಪರಿತೇ ಧನ್ವನೋ ಹೇತಿರಸ್ಮಾನ್ ವೃಣಗ್ಭಿಶ್ವತಃ ಅಥೋಯಿಷುಧಿಸ್ತಭಾರೆ ಅಸ್ಮನ್ನಿಧೇಹಿತಂ ನಮಸ್ತೆ ಅಸ್ತು ಭಗವನ್ ವಿಶ್ವೇಶ್ವರಾಯ ಮಹಾದೇವಾಯ ತ್ರಿಯಂಬಕಾಯ ತ್ರಿಪುರಾಂತಕಾಯ ತ್ರಿರಾಗ್ನಿಕಾಲಾಯ ಕಾಲಾಗ್ನಿರುದ್ರಾಯ ನೀಲಕಂಠಾಯ ಮೃತ್ಯುಂಜಯಾಯ ಸರ್ವೇಶ್ವರಾಯ ಸದಾಶಿವಾಯ ಶ್ರೀಮನ್ಮಹಾದೇವಾಯ ನಮಃ ನಮೋ ಹಿರಣ್ಯವಾಹವೇ ಸೇನಾನ್ಯೇ ದಿಶಾಂಚ ಪತಯೇ ನಮೋ ನಮೋ ವೃಕ್ಷೇಭ್ಯೋ ಹರಿಕೇಶೇಭ್ಯಃ ಪಶೂನಾಂ ಪತಯೇ ನಮೋ ನಮಃ ಸಸ್ಪಿಂಜರಾಯ ತ್ವಿಷೀಮತೇ ಪಥೀನಾಂ ಪತಯೇ ನಮೋ ನಮೋ ಬಭ್ರುಶಾಯ ವಿವ್ಯಾಧಿನೇನ್ನಾನಾಂ ಪತಯೇ ನಮೋ ನಮೋ ಹರಿಕೇಶಾಯೋಪವೀತಿನೇ ಪುಷ್ಟಾನಾಂ ಪತಯೇ ನಮೋ ನಮೋ ಭವಸ್ಯೇತ್ಯೈಕತಾಂ ಪತಯೇ ನಮೋ ನಮೋ ರುದ್ರಾಯ ತಥಾವಿನೇ ಕ್ಷೇತ್ರಾಣಾಂ ಪತಯೇ ನಮೋ ನಮಃ ಸೂತಾಯ ಹಂತಾಯ ವನಾನಾಂ ಪತಯೇ ನಮೋ ನಮೋ ರೋಹಿತಾಯ ಕಪತಯೇ ವೃಕ್ಷಾಣಾಂ ಪತಯೇ ನಮೋ ನಮೋ ಮಂತ್ರಿಣೇ ವಾಣಿಜಾಯ ಕಕ್ಷಾಣಾಂ ಪತಯೇ ನಮೋ ನಮೋ ಭವಂತಯೇ ವಾರಿವಸ್ಕೃತಾಯ ಔಷಧೀನಾಂ ಪತಯೇ ನಮೋ ನಮ ಉಚ್ಚೈರ್ಘೋಷಾಯ ಕ್ರಂದಯತೆ ಪತ್ತೀನಾಂ ಪತಯೇ ನಮೋ ನಮಃ ಕೃತ್ಸ್ರವೀತಾಯ ಧಾವತೇ ಸತ್ವನಾಂ ಪತಯೇ ನಮಃ ನಮಃ ಸಹಮಾನಾಯ ನಿಂವ್ಯಾಧಿನ ಆವ್ಯಾಧಿನೀನಾಂ ಪತಯೇ ನಮೋ ನಮಃ ಕಕುಭಾಯ ನಿಷಂಗಿಣೇ ಸೇನಾನಾಂ ಪತಯೇ ನಮೋ ನಮೋ ನಿಷಂಗಿಣ ಇಷುಧಿವತೇ ತಸ್ಕರಾಣಾಂ ಪತಯೇ ನಮೋ ನಮೋ ವಂಚತೇ ಪರಿವಂಚತೇ ಸಾಯೂನಾಂ ಪತಯೇ ನಮೋ ನಮೋ ನಿಜೇರವೇ ಪರಿಚರಾಯಾರಣ್ಯಾನಾಂ ಪತಯೇ ನಮೋ ನಮಃ ಶ್ರುಕಾಮಿಭ್ಯೋ ಜಿಘಾಗುಂ ಸದ್ಭ್ಯೋ ಉಷ್ಣತಾಂ ಪತಯೇ ನಮೋ ನಮ ಶ್ರೀಮದ್ಭ್ಯೋ ನಕ್ತಂಜರಭ್ಯ ಪ್ರಗುಂದಾನಾಂ ಪತಯೇ ನಮೋ ನಮ ಉಷ್ಣೀಷಿಣೇ ಗಿರಿಜರಾಯ ಕುಲುಂಚಾನಾಂ ಪತಯೇ ನಮೋ ನಮ ಶ್ರೀಮದ್ಭ್ಯೋ ಧನ್ವಾಮಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ಆತಂಗಾನೇಭ್ಯಃ ಪ್ರತಿತಧಾನೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ಆಯಚ್ಛದ್ಭ್ಯೋ ವಿಸೃಜದ್ಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋಸ್ಯದ್ಭ್ಯೋ ವಿದ್ಯದ್ಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ಆಸೀನೇಭ್ಯಶ್ಚ ಯಾನೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ಸ್ವಪದ್ಭ್ಯೋ ಜಾಗ್ರದ್ಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಸ್ತಿಷ್ಠದ್ಭ್ಯೋ ಧಾವದ್ಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಃ ಸ್ವಭಾಭ್ಯಃ ಸ್ವಭಾವದಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ಅಶ್ವೇಭ್ಯೋ ಅಶ್ವಪದಿಭ್ಯಶ್ಚ ವೋ ನಮಃ ನಮ ಆವ್ಯಾಧಿನೇಭ್ಯೋ ವಿವಿಧ್ಯಂತೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ಉಗಣಾಭ್ಯಸ್ತೃಗುಂಭದೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ವೃತ್ಸೇಭ್ಯೋ ವೃತ್ಸಪದಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ವ್ರಾತೇಭ್ಯೋ ವ್ರಾತಪದಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ಗಣೇಭ್ಯೋ ಗಣಪದಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ವಿರೂಪೇಭ್ಯೋ ವಿಶ್ವರೂಪೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ಮಹದ್ಭ್ಯಃ ಕ್ಷುಲ್ಲಕೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ರಥಿಭ್ಯೋ ರಥೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ರಥೇಭ್ಯೋ ರಥಪದಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಸ್ಯೇನಾಭ್ಯಶ್ಚೇನಾನಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಃ ಕ್ಷತ್ರುಭ್ಯಃ ಸಂಗ್ರಹೇತೃಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಸ್ತಕ್ಷಭ್ಯೋ ರಥಕಾರೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಃ ಕುಲಾಲೇಭ್ಯಃ ಕರ್ಮಾರೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಃ ಪುಂಜಿಷ್ಠೇಭ್ಯೋ ನಿಧಾರೇಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮ ಇಷಕೃಭ್ಯೋ ಧನ್ವಕೃಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮೋ ಮೃಗಯುಭ್ಯಶ್ಚ ನಿಭ್ಯಶ್ಚ ವೋ ನಮೋ ನಮಃ ಶ್ವಭ್ಯಶ್ವಪದಿಭ್ಯಶ್ಚ ವೋ ನಮಃ
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्तिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मेधुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः श्रोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय चापधान्याय च नमो वन्याय च कक्षाय च नमः श्रमाय च प्रतिश्रमाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चामभिन्नते च नमो भर्मिले च वरोधिने च नमो बिल्मिले च कवचिले च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पच्छाय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीक्षाय च कूर्याय च नमः पार्य य भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय चालाद्याय च नमः शिष्प्याय च भेण्याय च नमः शिखाय च प्रवाह्याय च नम हिरण्याय च प्रबध्याय च नमः कृगंशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्थल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आर्तदय्याय च निवेष्ट्याय च नमः पागंसव्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय च लभ्याय च नम ऊर्व्याय च शून्याय च नमः पन्याय च वन्नसज्जाय च नमो वकुरमाणाय चाभिघ्नते च नमः आख्यतते च प्रक्षितते च नमो वह्निरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजम्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्तेभ्यः द्रापे अन्धसत्पते दरिद्रन्नीललोहिता येषाम् वरुषाणामेषाम् वशूनाम् माभेर्मा रोमो येषाम् किञ्चन ममद याते रुद्रशिवातनोः शिवाभिस्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृजीवसे इमागुम् रुद्राय तपसे कभद्युने क्षयद्वीराय प्रभरामहे मद्यम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायजेभिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मानमुक्षरन्तमुतमानमुक्षितम् मानोदयेः पितरम् वोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानसोकेतन ये मान आयुषमानो गोषमानो अश्वेषु वीरिषः वीरान्मानो रुद्रभामिवधेर्हविष्मन्तो नमसा विधेमते
आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रमस्मेते अस्तु रक्षा च नो अधिज देव ब्रूह्यथा च नश्चन्म यच्छद्विवर्हाः स्तुहि श्रुतम् कर्तसदम् युवानम् मृगन्न भीममुपहर्तुमुग्रम् मृडाय हृत्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेनाः परिणो रुद्रस्य हेतुर्वृणक्त्वपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुश्वमीढ्वस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम् वसा नाजरपि नाकम् बिभ्रदागहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निवपन्तुताः सहस्राणि सहस्रधा बाहुवास्तव हेतयः तासामीशा न भगवः पराचीना मुखाकृधि सहस्राणि सहस्रजो ये रुद्राधिभूम्याम् तेषागुम् सहस्रयो जने मधन्वानि तन्मसि अस्मिन्महत्यह्नवेऽन्तरिक्षे भव अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवास्य दिगण्ठादिवकम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतया विशिधासः कभर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्बधिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचरन्ति सुगावन्तानि शङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयो जनेऽवधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतिचेर्दशो दिचेर्दशोऽर्भास्तेभ्यो नमस्ते नो मृळयम् ददेयम् विष्मायश्च नो द्वेष्टिषम् भोजम् भे दधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वारुगमिव बन्धनान् भृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतम् पाशामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः एनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः विष्णो सजाषसेवावर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसृतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तम् च माधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मवोजश्च मे सहश्च मायुश्च मे जरा च म आत्मा च मे धनोश्च मे जन्म च मे जमेऽङ्गानि च मे स्थानि च मे भरोगुंश च मे शरीराणि च मे ज्येष्ठम् च महाधिपत्यम् च मे मन्युश्च मे भामश्च मेमश्च मेऽम्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रथिमा च मे भर्ष्मा च मे द्राघुया च मे वृद्धम् च मे वृद्धिश्च मे भक्तिम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे त्रिषश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुहृदम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे
सुगञ्जमे सुमधञ्जम अर्धञ्जम अर्धिश्च मे क्लुप्तञ्ज मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सृञ्जमे मयश्च मे प्रयुञ्जमेनु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्ज मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्ज मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्ज मे लयश्च मरुतञ्ज मे मृदञ्ज मे यक्ष्मञ्ज मे रामयज्ञ मे जीवादुश्च मे दीर्घायुत्वञ्ज मे मित्रञ्ज मे भयञ्ज मे सुखञ्ज मे शयनञ्ज मे सोषाज मे सुदृञ्ज मे ऊर्च मे सौनृदाज मे पयश्च मे रसश्च मे घृतञ्ज मे मधु च मे सद्भिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्ज माउद्भिर्जञ्ज मे रजश्च मे राजश्च मे पुष्टञ्ज मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णञ्ज मे पूर्णतरञ्ज मे क्षिश्च मे कूजवाश्च मे अन्नञ्ज मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे निवाराश्च मे अस्माज मे मृत्तिकाज मे घरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीर्षञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मेऽग्निश्च आपश्च मे विरुधश्च मोषधयश्च मे कृष्णभच्यञ्च मे कृष्णभच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वृत्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कम्म च मे शक्तिश्च मेऽर्धश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे शिरौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षञ्च म इन्द्रश्च मे जौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च म उपागुंसुश्च मेऽन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च माश्रिणश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्धीज म आग्रजणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे जिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीपदश्च मे हारीयोजनश्च मे युद्धश्च मे बर्हिश्च मे वेदिश्च मे धिष्णयाश्च मे सृजश्च मे जमदाश्च मे ग्रावाणश्च मे स्वरवश्च मौरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे बोधभृत्य म आधवनीयश्च माग्नेर्धम् च मे हविर्धानम् च मे गृहाश्च मे सदश्च मे पुरोणाशाश्च मे वजनाश्च मे वृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे जौश्च मे शक्वरीरङ्गुलयोगिषश्च मे यज्ञेन कल्पन्तामृक्च मे साम च मे स्तोमश्च मे ययुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतञ्च मे होरात्रयोर्वृष्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दिच्यवाच मे दिच्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे पष्ठवाच मे पष्ठौही च मुक्षा च मे वशा च मर्षभश्च मे वेहश्च मे लड्वाञ्च मे धेनुश्च महायुर्यज्ञेन कल्पताम् प्राणायज्ञेन कल्पताम् अपानायज्ञेन कल्पताम् ज्ञानायज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनोयज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम्
एकाजमे तिस्रस्यमे पञ्चजमे सप्तजमे नवजम एकादशजमे त्रयोदशजमे पञ्चदशजमे सप्तदशजमे नवदशजम एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौचमे द्वादशच मे षोडशच मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चापितश्च क्रतुश्च सुमश्च मूर्धाजमयश्चान्तायनश्चान्तश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनर्यज्ञनेर्बृहस्पतिर्भ्रामदानिषद्विश्वे देवास्वोऽग्रवाजः पृथिवीमायुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याम् मनुष्येभ्यः सम्मा देवावन्तु शोभायै पितरो नमदन्तो ॐ शान्ति शान्ति शान्तिः ॐ तच्छञ्जोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्पुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगादुभेषजम् शन्नास्तु द्विपदे शञ्जतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिम् विश्वतो भृत्वा अर्चतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उदामृतत्वस्येशानः विदन्धेदातिरोहति एतावारस्य महिमा अतोज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येहा भवात्पुनः ततो विश्वम् व्यक्रामद शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयध्म शरद्धविः सप्तास्यासन्परिधयः त्रिसप्त समिधः कृताः देवायज्ञम् तन्वानाः अबध्नम् पुरुषम् पशुम् तञ्जज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् मृषराज्यम् पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः हर्जस्वामानिजज्ञिरे छन्दागुंसिजज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये देचो भयाततः गावोहजज्ञिरे तस्माद् तस्माज्जाता अजावयः यत्पुरुषम् यदधुः तथा व्यकल्पयन् मुखम् किमस्य कौ बाहो कामोरूपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहोराजन्यः कृतः ऊरोदस्य यद्वै स्यः पद्भ्यागुम् श्रोद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोर्जौ समवर्तत पद्भ्याम् भो निर्दिश श्रोत्रात्
तथा लोकानम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुजदासे घाता पुरस्ताद्यमुदा जहार शक्रः प्रभिद्वान् प्रतिशस्यतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भोधः